कश्चित् बालः यदानीं सुखं मास्ते तत्र बालकः भुक्त्वा पीत्वा मातुः स्तनं पीत्वा किमपि भुक्त्वा इदानीं सुखं शेते तद्वदेव संभक्ष्य सर्वभूतानि कृत्वा चैकारणमं जगत् यः शेते योगमास्थाय तस्मै बाला अत्ताचराचर गृह्णात् भगवती आद्या कालसंकर्षणी अपि संपूर्णं सृष्टिप्रपञ्चम् आत्मसात् कृत्वा यद्वा शिवः तं सृष्टिप्रपञ्चम् आत्मसात् कुर्वाणः अपि क्षुधितः भवति तस्य क्षुधा न व्येति तदानीं तत् भगवती स्वयं स्वात्मानं तस्य आहाराय समर्पयति इति महानय प्रकाशे लिखितम्। तो यावत् शिवः यावत् शक्ति संपृक्तः शिवः तावत् क्षयिष्णुः, यावत् शक्त्यतीतः शिवः प्रपंच अनवच्छिन्नः तावत् भवति अक्षय्यः। तादृशम् अक्षय्यं शिवम् उपास्य तज्जनः शक्तिचक्रजनितः प्रमुच्यते। तो यम शिवम मायामेतां तरन्ति ते मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। मायावच्छिन्नं परमेश्वरम् अभ्युपास्य स कदाचित् मायोत्तीर्णः नापि स्यात् न स्यात् किन्तु एकान्ततः मायायाधिष्ठानभूतं परमेश्वरम् अभ्युपास्य स तु जनः सुखं प्रमुच्यते। न केवलं प्रमुच्यते अपितु किं भवति स्वसंविद देवता चक्र ऐश्वरत्वम् अपि प्राप्नोति। संविद देवता चक्रेश्वरत्वम् अपि प्राप्नोति। तो संविद देवतायाः चक्रस्य ऐश्वर्यम् अपि प्राप्यते और केवल यत् परमेश्वरवत् तस्य विभवः भवति तर्हि एव आगमिकानां मते शिवतुल्यः जायते। शिव समान विभव तत्र वैभवः नाम पंचकृत्य कारित्व सामर्थ्यं तस्य उत्पद्यते। एवं विधाः अक्षयं शिवमुपास्य तज्जनः अर्थात स एव जनः यः पुरा आद्यचित् प्रसर मूर्तिं भवत्यां शिवे प्रविलीनां विभाव्य केवलम् अधिष्ठानं शक्तिलयाधिष्ठानत्वे शिवं प्राप्नोति स किं भवति शक्तिचक्रजनितः प्रमुच्यते। निर्विकल्प समाधौ साक्षात्कृत्य साधको जनाः शक्तिचक्रजनितो विषय अवभास रूप शक्तिचक्र प्रयुक्त जनमनः। वयं तु अस्माकं मते एवं स्फुरति अस्य अर्थः स्वशक्तिचक्र विभव प्रभवं शंकरं नुमः। तो स्वशक्तिचक्र विभव प्रभवं शंकरं नत्वा किं भवति सुगम बन्धात् प्रमुच्यते। स्वशक्ति संविद देवता चक्रेश्वरत्व प्राप्तिर्भवति। स्वसंविद देवता चक्रेश्वरत्व प्राप्तिर्भवति। तो विषयावभास रूप शक्ति चक्र विकल्प प्रसरस्य शक्ति चक्रे चक्रम उपास्य तु कदानीमपि निस्तरः नास्ति। विकल्पानां प्रहाणेन यह स्वशक्ति चक्र तत्र विकल्प क्षय इत्यादि उपायान् आसाद्य यह निर्बीज समाधौ स्वशक्ति चक्र योनि चक्रम तज्जन्मना तदाहुरागमिका बीज योन्यात्मका स्थिता इति प्रमुच्यते। तो तत्र शक्ति चक्रेण स्वसंविद देवता चक्रेश्वरत्व प्राप्तिः यदानीं भवति तदानीं शक्ति चक्र प्रयुक्त जन्मनः मोक्षश्च भवति। अत्र मोक्षो हि नाम शिवत्व प्राप्तिः, शिव समानत्व प्राप्तिः, शिव समान वैभवस्य प्राप्तिः। तो शिव समान विभवः यत् स्वयं तत्केवल तस्य शिवः स्वयं सुसमान वैभवं न प्रापयिष्यति। तस्य विनाभावभूता विमर्श शक्तिः साधकं तद्भावं प्रापयिष्यति। अतएव स्वशक्ति चक्रजनितः प्रमुच्यते। मोक्षस्य तत्र मोक्षः हि नाम शिवभाव प्राप्तिः। तत्र यावत् जीवति तावत्तु महायोगी यावत् जीवति तावत् जीवन मुक्तः और मुक्त तावत् शिवतुल्यः। यावत् महायोगी जीवति तावत् शिवतुल्यः। यदानीं तस्य देहपातानन्तरं स तु विदेह मुक्त शिव एव जायते। शिव एव केवलः शिव एव भवति। यदा तु सर्गावसरे सर्गाभिमुख्यं भजन्त्या आद्यचित् स्पन्दरूपया शक्त्या शिवस्य नीरक्षीरवत् संश्लेष रूपं सामरस्यं
तदा संकल्प रूपम सर्गानुगुणम वीर्यम शक्तिरुल्लसति। ये महारथानुसार मंत्रवीर्यानुभव इत्यादिवत् संकल्प रूपम अनुगुणम अत्र सामरस्यं निरीक्ष्य शिवस्य यदानीं सर्गावसरे आभिमुख्यं भजन्त्या आद्यचित् स्पन्दरूपया शक्त्या शिवस्य नीरक्षीरवत् संश्लेष रूपं सामरस्यं तदा संकल्प रूपम सर्गानुगुणं वीर्यं शक्तिरुल्लसति। स एष शक्तिरुत्थितः संकल्प रूपः शक्तिपीठः एष एव च सृष्टा जगतो महान् महातत्त्वरूपो ब्रह्म इति आगमार्थो उपन्यासमुखेन मातरं स्तौति। तो यह सर्गानुगुणम वीर्यम शक्ति है यद सर्गानुगुणम सर्ग सृष्टि कृत्योचितम या शक्ति यद्रूपम आसादयति ताम ताम रूपम तत् उत्थितः संकल्प रूपः शक्तिपीठ संकल्प रूपः सशुक्रोण इच्छायाः यत् संकल्पः स्वेच्छाया प्रथमा त्रुटिः इच्छायाः प्रथमा त्रुटिः या भवति सा एव प्रथमा त्रुटिः इदानीमपि तस्याः सर्वया इच्छा स्वेच्छाया प्रथमा त्रुटिः इति शिव तत्र शैवदर्शने किं शिवदृष्टि इत्यस्मिन् इच्छाया या प्रथमा त्रुटिः सा एव दक्षिणाचार्ये कामकला इति रूपेण अभिधीयते। कामकला स ईक्षत सो कामयत अर्थात सो कामयत तदानीं तस्य परमेश्वरस्य या सशिक्षोन्मेष विषया कामना भवति सा एव कामना सृष्टिं व्याप्नोति। तो तस्याः कामकलायाः अपि संकल्परूपायाः शक्तिपीठ इत्यत्र तत्र कामगिरिपीठ कामपूर्ण जकाराख्य श्रीपीठान्तरणी कामगिरिपीठ एव शक्ति संकल्परूपः शक्तिपीठः। येष एव च सृष्टा जगतो महान् महत्तत्त्वरूपो ब्रह्म इति आगमार्थोपन्यासमुखेन मातरं स्तौति। अम्ब शक्ति वपुषा त्वयोन्मिषत् अम्ब शक्ति वपुषा त्वयोन्मिषत् रूपया समरसः शिवो यदा रूपया समरसः शिवो यदा यत्तदोल्लसति वीर्यमूर्जितम् यत्तदोल्लसति वीर्यमूर्जितम् पीठ एष हि महास्त्वदुत्थितः। पीठ एष हि महास्त्वदुत्थितः। तो अत्र पीठः किम् पीठरूपिण्यापि पीठः भवति तत्र अधिष्ठानभूत यत्र भगवत्याः तत्र पीठ कामपूर्ण जकाराख्य श्रीपीठान्तरनिवासिनीम् आगमिकेषु पीठत्रयं भवति। कामगिरिपीठः पूर्णगिरिपीठः उड्यानपीठ जालंधरपीठः और श्रीपीठः। तो पीठ एष हि महास्तदुत्थ परमार्थतः पीठस्य किं स्वरूपम् हे अम्ब शक्तिरूपेण यत् त्वया समरसः शिवः यदा त्वया उन्मिषत् रूपया शक्तिवशया शक्ति वपुषा यदानीं तद् उन्मिषत् रूपया शिवः यत् ऊर्जितं वीर्यम् उल्लसति शिवरूपेण। अस्य केनचित् ये टीकापि वर्तते अस्य अन्वयः कृतः। प्रथम अम्ब द्वितीयः किं यदा तृतीयः किम् उन्मिषत् त्वया अम्ब यदा उन्मिषत् त्वया शक्तिवपुषा पंचमः किम् त्वयोनि त्वयोनि तव योनि यत् पंचमः क्व योनि त्वया त्वयोन्मिषत् अत्र विच्छेदः त्वया उन्मिषत् एवं भविष्यति विच्छेदः त्वया शिवो त्वया उन्मिषत् रूपया त्वया उन्मिषत् रूपया यदा शिवः उल्लसति तदा ऊर्जितं वीर्यं महास्त्वदुत्थितः ऊर्जितं वीर्यम् एव पीठः। वीर्यं शक्तिः मंत्रशक्तिः तत्र ये एवं अस्य पदसंगतिः अर्थात अन्वयः भविष्यति। एम्ब जगत सर्गार्थम उन्मिषद रूपया सव्यापारया शक्ति बुभुषा
आद्यचित् स्पंद रूप शक्ति विग्रहया त्वया यदा सह त्वया सह यदा शिवो नीरक्षीरवत् समरसः सर्गावसरी साम्येन अविभाव्य विभागवत्तया संश्लिष्टो भवति तदा तदूर्जितं बलवत् सर्गानुगुणं संकल्प रूपं वीर्यं शक्तिर उल्लसति शक्तितः उद्गच्छति। श्रवणम्। जी स्वामी जी। येष संकल्पः तदुत्थितः त्वत्तः शिवे तु संकल्प विकल्पानां तत्र न भवति किमपि क्षणादि व्यापारः शिवसंपृक्तायाः शक्तेरेव एतत्तत् व्यापारेषु प्रवृत्तिर्भवति। एष संकल्पः त्वदुत्थितः त्वत्तः सम्भूतः पीठो हि। तो ये संकल्पः शिक्षोन्मेष रूप संकल्पः भवति त्वदुत्थितः त्वत्तः जायते त्वत्तः सम्भूतः अस्य एव नाम भवति पीठः। पीठ नाम कामपूर्ण जकाराख्य श्रीपीठान्तरण्य तत्र पीठादीनां पीठेषु एव भगवत्याः यदि भगवती सर्वव्यापिका भवति न वा सर्वरूपमयी देवी सर्वं देवी मयं जगत् मयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वर। किन्तु विश्वान्तरवर्ती पीठेषु शक्त्याः तत्र तत्र उपलब्धिः सर्वाधिका भवति न वा भवति स्वामी। तो पीठस्थितायाः यथा तत्र एक अष्टोत्तर शत शक्तिपीठानां निरूपणावसरे देवी भागवते किमुक्तं मूलाधारे योगीनां मूलाधारे कुंडलिनी रूपेण देवी विराजमाना भवति तस्यां कुंडलिन्यां सर्वेषाम् एव पीठानां स्थितिर्भवति। तो मूलाधारे कामगिरिपीठे यत् वीर्यम् उल्लसति भगवत्याः शक्तिरूपेण यदुल्लासः भवति तत् ततः उद्गच्छति एष संकल्पः भवति पीठः पीठात्मका पीठो हि पीठ एव महान् महत्तत्वरूपो ब्रह्मा जगत् सृष्ट्वा पुराणेषु सांख्यदर्शने च प्रसिद्धः। तत्र पीठ नाम महान् महत्तत्वरो एव पीठः। त्रिदेवानां पक्षे येषां कामगिरिपीठः ब्रह्मात्मकः पूर्णगिरिपीठः विष्णुआत्मकः और जालंधरपीठः शिवात्मकः श्रीपीठः परब्रह्मात्मकः। श्रवणम्। जी स्वामी। महत्तत्वस्य ब्रह्मरूपत्वं मनोमतिर्महान् ब्रह्मा इत्यादि पदैराख्यातं तत्र उपनिषदां शाङ्करभाष्यादौ मनोमतिर्महान् ब्रह्मा तत्र महत्तत्वं समष्टिबुद्ध्यात्मकं हिरण्यगर्भ एव ब्रह्म। दुर्गा सप्तशत्यामपि निर्गत्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः इत्यत्र ब्रह्मणो व्यक्तादि प्रसंगः निर्गत्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः को भवति यदानीं हिरण्यगर्भ ब्रह्मा भगवतीं स्तूयमानः तत्र मधुकैटवाभ्यां भीतः त्रस्तः भगवन्तम् आकारयति नारायणं श्रीहरिश्च सुखं शेते पादप्रसारिकया। तो तदानीं ब्रह्मा साक्षात् तत्र ब्रह्मा नाम हिरण्यगर्भः भगवतः स एकस्मिन् तस्मिन् नाले न जाने कतिचित् कल्पपर्यन्तं तस्मिन् एव मुह्यमानः स्थितः। तस्मिन् ततः निर्गत्य तु तत्र हिरण्यगर्भेण साक्षात् ब्रह्मण भगवान् श्रीहरि उत्थापयितुं न शक्यते वा? तो सतो ब्रह्मा या आद्याशक्तिः भगवन्तं शाययति तां स्तुतवान् न तु ईश्वरं किन्तु तां प्रबोधं च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं नियतामाशु तत्र तां सा एव आद्या भगवती अत्र हिरण्यगर्भः महत्तत्वात्मिका पीठरूपेण स्तुता तच्च स्वकार्य परंपरया जगत सृष्टि सा शक्ति महत्तत्वभूता ये महत्तत्वभूता मूर्ति रहस्य वैकृतिक रहस्य अत्र सांख्य योग समाश्रयः अपि वर्तते। शाक्तागमेषु सांख्यमतम् अपि केचित् स्वंशेषु स्वीकृतं प्राधानिक रहस्य प्रधानम् अचेतनं प्रधानम् अपि भगवत्या स्फूर्जितः एवं युवतयः सद्यः पुरुषत्वं प्रवेतिरे
चक्षुष्मन्तो नुपश्यन्ति नैतरे तद् न एतद् नेतरे तद्विदो जनाः इति सांख्ययोग समाश्रयः अपि अत्र दुर्गासप्तशत्यां विद्यते। तथा ही अप एव ससर जादौता सुबीज बीजम अवासृजत इत्यादि अत्र बीजम भगवतः संकल्प एव मायावृत्ति रूप इति अवधेयम्। तो यद निर्गत्य दर्शने तस्तो ब्रह्मणो व्यक्त जन्मना सकुतस्मादागता नेत्रास्य नासिका बाहु हृदयेभ्यः तथोरस नेत्रेभ्यः मुखात् आस्य मुखात् बाहु हृदय इत्यादिभ्यः निर्गत्य सब ब्रह्मणः पुरतात् आगता भगवतः शाययित्री योग निद्रा कालकर्षिणी। वस्तुतः कालकर्षिणी नाम एक कालकर्षिणी रामचंद्र महाभागा तर्ह्येव कालकर्षिणी भवति प्रलीने प्रपंचे यदानीं भगवान् योगिद्रामास्थाय शेते तदानीं भगवतः पार्श्वपर्दन परिवर्तनं कदानीं स्यात् भगवतः व्युत्थानं कदानीं स्यात् तत्सर्वं तु स्वतः सुगम शयानः भगवान् स्वयं मोहितुं न शक्नोति। तो तदानीं कालकर्षिणी नाम कालरूपिणी या शक्तिः संकर्षणस्य भगवान् संकर्षणः तस्य यथा इदानीं ये घटिकायन्त्रम् आदाय कश्चित् कथयति एतावत्पर्यन्तं यदि टाइम टेबल इत्यस्य कालरक्षककालस्य गणनायाः कृते कश्चित् घटिका हस्तेन जनः वर्तते तद्वत् काल तत्र घटिकाम् आदाय कालसंवित्तिरूपिणी घटिकाम् आदाय संकर्षणरूपिणी अनन्तरूप भगवान् तत्र भगवतः संपूर्णं तत्र पार्श्वपरिवर्तनं व्युत्थानं शयनं तत्सर्वं भगवत्या तत् तेनैव भगवता अनन्तेन एव नियम्यते। अनन्त एव तावत् तत्र कस्मिन् गुह्यागमेषु भगवान् अनन्त एव कालकर्षिणी कालाग्निरुद्र स एव कालाग्निरुद्रः स एव भगवान् कालकर्षिणी शक्तिः और स एव भगवान् अनन्तः तदानीं जागरति। तो हिरण्यगर्भे ब्रह्मणा या शक्तिः आराधिता सा शक्ति वस्तुतः कालकर्षिणी एव अनन्तः जागरति। फणासहस्ररजिते नागपर्यङ्गभूषिते यः शेते योगमास्थाय तस्मै निद्रात्मने नमः। तो तत्र महाभारते यत् लिखितं योगमास्थाय फणासहस्ररजिते नागपर्यङ्के भगवान् अनन्तः तदानीं जागर्ति एव। अनन्तस्य एव तावत् कालसङ्कर्षणत्वं केचन भवन्ति अनन्तसारूप्यं प्राप्ताः ये अनन्तोपासकानां कालमानम् अतीव सूक्ष्मं भवति। घटिकायन्त्रेण तादृशं सूक्ष्मतया कालः कालस्य गणना न शक्यते। एभ्यः केवलं योगमार्गेण ध्यानेनैव कालस्य एभ्यः गणना कर्तुं शक्यते। अर्धघटिकायानन्तरं यत्फलानन्तरं किं करणीयं तत्सर्वमेभ्यः अंजसि इव ज्ञायते। तत्र किं किं भवति कालस्य सूक्ष्म विवेकजं ज्ञानं विवेकजन्यं ज्ञानं येषां सदैव परिवर्ति तेन तेन एभ्यः सम्पूर्णं ज्ञातुं शक्यते। घटिकायन्त्रस्यपि कैकेषाञ्चित् आवश्यकता न भवति अनन्तोपासकानां। तो सा एव भगवती कालकर्षिणी हिरण्यगर्भेण ब्रह्मणा आराधिता। निर्गत्य दर्शने तस्थो ब्रह्मणो व्यक्त जन्मनः इत्यत्र ब्रह्मणो अव्यक्त जन्मनः इति उक्तं। ब्रह्मणः अव्यक्तं मूलप्रकृतिरेव ततो जातं तु महत्तत्वम्। ब्रह्मणो अव्यक्तम् अव्यक्तात् महत् महतः महतो अहङ्कारः त्रिविधो अहङ्कारः अहङ्कारात् पंचतन्मात्राणि पंचतन्मात्रेभ्यः अखिलं जगत् पंचतन्मात्रेभ्यः पंचमहाभूतानि पंचमहाभूतेभ्यः यत् किमपि भूतभौतिकं विद्यते तत्सर्वम् उत्पद्यते। तो अतः एव तत्र मनो मतिर्महान् ब्रह्मा इति साधारणतया पौराणिकेषु यत् ब्रह्मा इति पदे निर्दिश्यते तत् वस्तुतः महत्तत्वमेव समष्टिबुद्ध्यात्मकं महत्तत्वम्। अव्यक्तं मूलप्रकृतिः तो सा एव मूलप्रकृति कालकर्षणी रूपी अत्र हिरण्यगर्भेण ब्रह्मणा तत्र कविना महाकविना अत्र स्तूयते।
तच्च स्वकार्य परंपरया जगत सृष्टि सा तन्महत्तत्वं स्वकार्य परंपरया कार्यं महत् अहंकार इत्यादि परंपरया जगतः सृष्टा शक्ति संकल्पस्य वीर्यत्वं तु मनुना अभिउक्तप्रायम् अप एव ससर्जादौ तासु बीजमवासृजत् इत्यादि अत्र बीजं भगवतः संकल्प एव मायावृत्तिरूपेण अवधेयं तत्र केषाञ्चित् मते पीठ इति पदेन पृथिव्यादि पञ्चपीठानाम् अपि तत्र ग्रहणं भवति किन्तु अत्र समन्वयेन पीठ नाम कामपूर्णजकार इत्यादि नाम एव पीठः यद्वा मातृका पीठः मातृकाणाम् एव पीठ इति पदेन यत्र पीठेश्वर्या महाघोरा मोहयन्ति मुहुर्मुहुः इति वचने अस्य व्याख्यानावसरे आगमशास्त्रिभिः पीठाः मातृकाचक्रात्मकः पीठः तत्र ये आदिमान्त्य अहर्निशं यज्जनाः तत्र संपूर्णं वाग्व्यापारं न सोऽस्ति प्रत्ययः लोके यः शब्दानुगमात् इति शाब्दी सृष्टिम् अनुसृष्य सा एव जनान् भ्रामयन्ति सा एव मोक्षहेतुभूता भवति विरामेन शक्तिचक्रस्य मातृकाचक्रस्य भ्रमणेन संपूर्णं जगति स्वस्वव्यापारे प्रवर्तते मातृकाचक्रस्य विरामेन तस्य संहारमुखेन तदैव चक्रं मोक्षाय भवति अतएव मातृकाचक्रम् एव मोक्षः इति आगमिकेषु ये सिद्ध स्वतंत्रानंदनाथादय सिद्ध स्वतंत्रानंदनाथः आसीत् मातृकाचक्र विवेकस्य कर्ता तस्य मते पीठत्वेन पीठानि भवन्ति मातृका एव पीठचक्रस्य चराचरात्मकस्य विराट विग्रह रूपस्य स्थूल शिक्षादिपञकस्य प्रसूर भवति इति आगम संप्रदाय प्रसिद्धमर्थं वन्यस्यन् मातरं स्तौति या शिवे स्फुरणशक्तिरक्षया या शिवे स्फुरणशक्तिरक्षया क्षमादिपञ्चकनिविष्टभातनुः समाधिपञ्चकनिविष्टभातनुः सा महद्भवति वीर्यमग्रिमम् सा महद्भवति वीर्यमग्रिमम् यन्मयी त्वमसि पीठचक्रसूः यन्मयि त्वमसि पीठचक्रसूः। हे शिवे उपरि श्लोकोक्ते सप्ततितमे श्लोके या शक्तिः प्रोक्ता सा एव क्षमादिपञ्चकनिविष्टभातनुः क्षमादिपञ्चक पृथिव्यप्तेज वायु आकाश इत्यादिषु निविष्टा स्वप्रकाशात्मशरीरवती या स्फुरणशक्तिः अक्षया सा महत् भवति सा एव शक्तिः महत्तत्वात्मिका भवति और सा किम रूपा अग्रिमं वीर्य रूपम तो यन्मयी त्वमसि भवति तत्र महत्तत्वात्मिका भूत्वा पीठचक्रसु पीठचक्रस्य प्रसवित्री अर्थात् पीठचक्रं निर्माति भवति पीठचक्रं निर्माति तत्र पीठचक्रं किम् इति अग्रे वक्ष्यते। हे शिवे इति संबोधनं यद्वा शिवे इति सप्तम्यन्तं हे शिवे तत्र हे या शिवे स्फुरणशक्तिरक्षया संबुध्यन्ते शिवा इति शिवा इत्यस्य संबुद्धिः शिवे भविष्यति शिवे एवं आचार्य और शिवे और या शिवे तत्र शिवे सप्तम्यति अधिकरणे या शिवे स्फुरणशक्तिरक्षया शिवे शक्तिरूपेण या स्फुरणशक्तेः अक्षया तत्र चक्षुरादिद्वारेण बहिर्यः पृथिव्यादि पंचके प्रकाशात्मिका या यत् शरीरं निविष्टं भवत्या यत् शरीरं निविष्टं सा एव महत् भवति तदग्रिमं वीर्यं महत्तत्वनाम्ना प्रसिद्धं भवति यन्मयी तत्र यन्मयी महत्तत्वमयी त्वं पीठचक्राणां प्रसवित्री यत्त्वमसि तदैव पीठादिचक्राकारेण पीठादिरूपं भवति बिभर्ति स्वात्मानं बिभर्ति यद्वा एतान् जनयति। हे शिवे इति संबोधनं यद्वा शिवे इति सप्तम्यन्तं तशैव पक्षे शिवे शिवे या शक्तिः विराजमाना
यद हे शिवे हे भगवती साक्षात् भगवतीमेव साक्षात् किं संबोधयति। यन्मयि यादृशे महतत्वरूपेण विकृता त्वं स्थूलस्य चराचरात्मकस्य विराट शरीर रूपस्य जगतः पीठचक्र रूपस्य प्रसूरसि। तो ये पीठानां तत्र व्यष्टिरूपाणि पीठानि भवन्ति। पीठानि भवन्ति क्व बहिरेव शक्तिपीठाः। पीठशब्दः पुल्लिङ्गान्तं नपुंसकान्तं वा? पीठः पीठं वा? पीठमेव स्यात् आचार्य मन्ये। पीठम्। एवं। तो पीठानि यानि पीठानि सन्ति तानि एव शरीरेऽपि सन्ति। तत्र पञ्चाशद् वर्णात्मकापि पीठा अत्र अग्रे वक्ष्यति। अक्ष इति यत् पीठचक्रसूः भातनुः क्ष्मादिपञ्चक इत्यादि रूपेण तत्र पीठस्य यद्यपि अत्र न कृतम् अक्षरात्मकः पीठचक्र इत्यस्य मातृकाक्षरात्मको अर्थः अत्र न उपलभ्यते, तथापि तत् अवचनेनैव वाच तत्र वाक्यशेषत्वेन स्वयं ऊहितुं शक्यते यत् पीठ इति नाम भवति मातृकाक्षराणि। तो यथा मातृकाक्षराणि अकारादि क्षकारान्त मातृकाक्षराणि शरीरे विन्यस्यन्ति तथैव 50 पीठानामपि शरीरे विन्यासः भवति। न्यासः भवति। यन्मयि यादृशे महत्तत्वरूपेण विकृता त्वं स्थूलस्य चराचरात्मकस्य विराट रूपस्य जगतः पीठचक्र रूपस्य प्रसूरसि। तो विराट रूपम विराट पीठः यत्र ये शक्तिपीठानि सन्ति यत्र ये परमे तत्र किं तत्र पीठानां निर्माण यत्र शक्ते विष्णुना बाणेन छिन्नं शरीरं सती दाह प्रसंगे यत्रापि शरीरस्य अवयवानि निपतितानि विश्वे तत्तत् पीठ तत्र पीठानां तत्र पीठानि समुत्पन्नानि और यत्र मातृका शरीरे मातृका अकारादि क्षकारान्त रूपेण मातृका पीठस्य स्थानानि जातानि तेषाम् अनुरूपाणि। तो कायस्य व्यष्टिरूपस्य समष्टिरूपस्य च पीठत्वं महानय प्रकाशे अपि उक्तम्। पद्यटीकायाम् उपादितम् इयञ्चागमनिकी प्रक्रिया सांख्यप्रक्रियातो भिद्यते। सांख्यं हि महतत्वाद् अहङ्कारो अहङ्कारात् तन्मात्राणि तन्मात्रेभ्यः स्थूलभूतानि इति मन्वन्ते। अत्र तु तन्मात्रो अधिकान् महतः स्थूलशक्तिरुक्ता। वेदांत प्रक्रियायास्तु अत्र संवादः। वेदान्ते सूक्ष्मशरीरोपाधिकात् हिरण्यगर्भात् ब्रह्मण स्थूल सृष्टिरुक्ता। पुराणेषु ब्रह्मण एव स्थूल सृष्टिरिति पुराणेभ्योऽपि नास्य विसंवादः इति तत्र सांख्यमतानुसारी वेदान्तमतानुसारी और पुराणेभ्यः अविरोधेन इतर महत्तत्व इति पीठ चतुर्थे उल्लासे यत् तत्र यद्यपि मे शैवागमिकाः सांख्यशास्त्रं न सत्कुर्वन्ति। क्वचित् एवमपि लिखितं तत्र सांख्य सख्य व्यसनिता भवताम् एवं सांख्यशास्त्रेण भवतां कश्चित् सख्य विशेषः वर्तते अतएव भवता एवं प्रतिपाद्यते एवं लिखितम्। सांख्यापि एभ्यः यतोहि तत्र सांख्येषु यत् षट्त्रिंशत् तत्त्वानि भवन्ति तेषां गुणानि सन्ति तद्वत् तेषां षट्त्रिंशत् तत्त्वे बुद्ध्यादितत्त्वानां और अन्येषामपि तेषां तत्त्वात्मकत्वं सांख्यैः न स्वीक्रियते। अतएव तत् महत् कश्चित् विरोधः समायाति। किन्तु अत्र केवलं महानय प्रकाशे यत् चतुर्थोल्लासे पद्यटीकायां यद् लिखितं तदैव सांख्यप्रक्रियातो भिन्नं वर्तते। किन्तु अत्र अस्मिन् व्याख्यात्रिणा सांख्य वेदान्त और पुराणेतिहासेभ्यः अस्य व्यष्टिसमष्टि शरीरयोः तत्र जगतः पीठचक्ररूपत्वं जगतः पीठचक्रस्य रूपत्वं तस्य जनयितृत्वं तस्य कर्तृत्वं भगवती एव इति साधितम्। शोभनम्। जी स्वामी चरण।
या शिवे अक्षया स्फुरण शक्ति भूत सूक्ष्म सूक्ष्म भूत पंजके निविष्टा सती महदरूपतां प्राप्ता सती जगदरूप पीठ चक्र प्रसूः पूर्व मुक्ता सा मध्ये पीठ चक्र निकरैः निकर एकधर्मिणी अपि पीठ चक्र निकरस्य समन्ततः स्थिता पीठ चक्र रहिता सविकल्प समाधौ लक्ष्यते। तत्र अग्रे पुरापि ये शिवे इति अत्र सप्तम्यन्तम् एव समीचीनं प्रतीयते, किन्तु अग्रे शिवे इति शिवे अक्षया स्फुरणशक्तिः सूक्ष्मभूतपञ्चके निविष्टा महत्तत्त्वभावं प्राप्ता तत्र अव्यक्तादिद्वारेण इति अत्र स्वयमेव ऊहनीयं। सा मध्ये पीठचक्रनिकरैकधर्मिणी अपि पीठचक्रनिकरस्य समन्ततः स्थिता पीठचक्ररहिता सविकल्पसमाधौ लक्ष्यते। यः स्वतः तस्मिन् स्फुरणशक्त्यां पीठचक्रं न भवति सा एव शक्तिः जगदरूप पीठचक्रं निर्माति और तस्य पीठचक्र रहिता सविकल्प समाधौ लक्ष्यते, पीठचक्र सहिता व्युत्थान दशायां लक्ष्यते, निर्विकल्प नहीं पीठ शक्ति सहिता रहिता सविकल्प समाधौ लक्ष्यते, निर्विकल्प समाधौ उद्यमेन तु पीठचक्र निकरस्य प्रविलये सति तत् व्यवधान शून्य चित्तैः सद्वे यत्र समाधौ पीठचक्र रूप प्रतिबंधकराहित्येन अप्रतिबद्धा आविर्भावा सर्वात्मना लक्ष्यत इति आगम संप्रदायिकानाम् अनुभव सिद्धम् अर्थम् उपन्यस्यन् तन्मुखेन अम्बां स्तौति। पीठचक्र निकरैकधर्मिणी पीठचक्रनिकरैकधर्मिणी त्वं स्थिता च सततं समन्ततः त्वं स्थिता च सततं समन्ततः सद्भिरुद्यमनिरन्तरात्मनि आत्मभिः तद्भिरुद्यमनिरन्तरात्मभिर् लक्ष्यसेम्मनिरवग्रहोदय लक्ष्यसेम्बनिरवग्रहोदय पीठचक्रनिकरैकधर्मिणी संततं सततं समन्ततः त्वं पीठचक्रनिकरैकधर्मिणी पीठचक्रनिकरः धर्मः यस्य तादृशी त्वं सततं समन्ततः सततं कालव्यवधान शून्यं शून्य समन्ततः देशपरिच्छेदरहिता त्वं स्थिता। तो तत्कथं ज्ञायते सद्भिरुद्यम निरन्तरात्मवियेषां निरंतर उद्यमशील उद्यमः किम् उद्यमो भैरवः उद्यमोऽन्तः परिस्पन्दः अन्तर्मुगतया पुनः स्वशिवे विश्रान्तिं विभजिषवः ये साधवः योगिनः सन्ति तेभ्यः लक्ष्यसे तेभ्य क्व लक्ष्यसे हम अतैः अंतर निरंतरम आत्मभिः लक्ष्यसे निरवग्रहोदया अवग्रह व्यतीता अवग्रह वर्जिता सदैव उदिता सततोदिता स्वाभ्यंतरे स्वसंविदाकारतया लक्ष्यसे। उपरि यत् प्रोक्तं पीठचक्र इत्यादि अन्वयः तदाकारेण परिणताः तत्सर्वं कैः ज्ञायते कथं ज्ञायते तो पुस्तकेभ्यः तत्र यत् पुरा तु केवलं वीर्यमग्रिममयि त्वमसि पीठचक्रभू इति आगमसिद्धान्तम् अनुदितं, किन्तु आगमसिद्धान्ते सिद्धेभ्यः यत् प्रत्यक्षम् अनुभूतं समाधि निर्विकल्प सविकल्प समाधि दशायां तत् कथं भवति हे अम्ब त्वं निरवग्रहोदया सततोदिता तस्य किं भवति अनावृतरूपत्वात् अनवच्छिन्नरूपत्वात् तत्र प्रसरव्याघातवर्जितं यत् सततोदितं रूपं तत् आत्मभिः निरन्तरात्म ये उद्यमे सततं चरवणाध्यास उद्योगादौ ये निरन्तरं तत्र अहर्निशं क्षणमात्रम् अपि ये न तिष्ठन्ति ब्रह्माकारवृत्तिं विहाय तद्वत् शिवा विना भावेन स्वात्मानं स्वात्मविमर्शे ये सर्वथा अप्रमत्ताः
तेभ्यः एवं विधा भवति लक्ष्यसे अर्थात प्रत्यभिज्ञायसे अनुभूयसे। श्रवणम्। जी स्वामी चरण। अथ विविधेन उच्चारणेन वीरतां शिवत्वं प्रपद्यमानो। वीरः नाम विविधेन वीरताम् ईरयति प्रेरयति। अत्र वीर इति शब्दस्य विमर्शं मीरयति इति वीरः, विकल्पं मीरयति इति वीरः, यथा धियं मीरयति इति धीरः इति प्रसिद्धम् अन्यत्र। धीरः नाम धियं बुद्धेः, तत्र वैदिकेभ्यः पशुभावमापन्नेभ्यः धियो यो न प्रचोदयात् इति तु ईश्वरः प्रार्थिते। यः अस्मदादीनां बुद्धेः प्रेरकः, तत्र स्वयं ईश्वरभावं प्राप्तः स्वबुद्धिं प्रेरयति। यथा स्वबुद्धिं प्रेरयति तथैव अन्येषां बुद्धिं प्रेरयितुं तस्य सामर्थ्यं जन्यते। ते भवन्ति धीराः। एवमेव वीरा नाम विविधेन उच्चारणेन वीरतां प्रपद्यमानो योऽयमक्षरगणः तं तन्त्रागमशास्त्रप्रसिद्धं त्रिधामकं बिन्दुनाद बीजरूपेणावस्थात्रयम् अवन्तम् अवस्थात्रयवन्तम् अन्त्यमीशं मतभेदेन बिन्दुरूपं नादरूपं वा प्रविलयकाले प्रपद्यते। तो विविधेन उच्चारणेन वीरतां प्रपद्यमानः। शिवत्वं वीरत्वं शिवत्वम् एव तावत्। तत्र वीराः प्रायशः यः शिवसद्भावं प्राप्य, यत्र वीर इति पदस्य को अर्थः अस्य अत्र उदाहरणं दीयते। तत्र सकृदेव येन मम पार्श्वे सुवर्णशकलं वर्तते, सुवर्णं वर्तते, पित्तलं न हि यदि प्रामाणिकेन तत्र यदि येन निश्चप्रजं ज्ञातं सकृदेव एकवारमेव, तो पश्चात् सः केनापि व्यामोहितः तत्र आर्भट्या तान् निवारयति। वीरभावम् आसाद्य स्वमते अवस्थातुं यः आर्भटी तत्र आर्भटी अपेक्षते तस्य नाम वीर। वीराचारः प्रसिद्धं। सर्वाचारेषु वीराचारः सर्वाधिकं मन्यते वाममार्गे, विशेषतया वाममार्गे। अतएव वीरतां प्रपद्यमानः विविधेन उच्चारणेन वीरतां प्रपद्यमानः। अत्र उच्चारणं तंत्रसारोक्तम् उच्चारणं भवति। अगजटतपयदादीनां कंठतालु उरः मूर्धा दंत औष्ठ इत्यादि स्थानेभ्यः उच्चारणम् अत्र अस्य प्रयोजनम् अत्र नास्ति, तस्य व्यापारः। उच्चारणं वृत्तेः मूल कंद नाभि हृदय कंठ तालु और किं भवति भ्रूमध्य बिंदु नाद नादांत शक्ति इत्यादि रूपेण शक्ति व्यापिनी उन्मनी समनी उन्मनी द्वादशांत पर्यन्तं यत् उच्चारणं भवति तस्य नाम भवति उच्चारणं। विविधेन उच्चारणेन येषु 13-12 स्थानेषु वा उच्चारणेन विविधोच्चारणम् अनेन उच्चारणेन शिवत्वं वीरतां प्राप्तः भवति। वीरतः ईरणेन विविधेन वीरताम्। ईरणेन विविधेन वीरताम्। योऽयमक्षरगणः प्रपद्यते योऽयम् अक्षरगणः प्रपद्यते अन्त्यमीशमसितं त्रिधामकम्। अन्त्यमीशमसितं त्रिधामकम्। वर्णशक्तिपदवी च चित्कला। वर्णशक्तिपदवी च चित्कला। विविधेन उच्चारणेन यद् वीरतां प्राप्यते, विविधेन ईरणेन उच्चारेण या वीरभावं वीरतां शिवत्वं प्राप्यते, शिवभावः प्राप्यते। योऽयम् अक्षरगणः प्रपद्यते। अक्षरगणः तत्र अकारम् आरभ्य क्षकारपर्यन्तम् अथवा ये तत्र अकारम् आरभ्य अहकारपर्यन्तं तत् 12 षण्ढ्यवर्ज्य 12 स्वरेभ्यः अपि कैषाञ्चित् मते अस्य संगतिः क्रियते। अन्त्यमीशमसितं त्रिधामकं। त्रिधाम वह्नि तत्र त्रिधाम जागरण स्वप्न सुषुप्ति यद्वा बिंदु बीजनाद बीजरूप धामः अवस्थात्रय जागृत स्वप्न सुषुप्ति इत्यस्य अन्त्ये यः भवति किं तुरीयधामः। तो तं त्रिधामकं वर्णशक्ति पदवी, वर्णानां या शक्तिः, वर्ण शक्ति पदवी च चित्कला, वर्णानां शक्तिः। तो त्रिधाम अर्थात क्वचित् अनलार्क शशि विग्रह इत्यपि कैश्चित् अर्थः कृतं। तो तत्र वर्ण शक्ति पदवी च चित्कला, वर्णानां या शक्तिः। उपवर्षाचार्य मते वर्णा एव तु शब्दाः, ते भवन्ति
किं वर्णस्फोटवादिनः भवन्ति स्म आद्याः अस्य पाणिनेः पूर्ववर्तिनः वैयाकरणाः। तो वर्णा एव शब्दाः एकैकस्य वर्ण यथा ईश्वर इच्छा एव कस्य पदस्य को अर्थः का अर्थः इति ईश्वरेच्छया नियम्यते। सा ईश्वर इच्छा तस्य शक्तिः इति नामधेया भवति। एवं कस्य वर्णस्य को अर्थः इति इत्यपि ईश्वरेच्छया परमेश्वर इच्छया एव निर्णीयते। ककारादि वर्णानां शक्तिः खकारस्य शिव ककारस्य शक्तिः और खकारस्य ईश्वरः गकार सदाशिव सदाशिवः। एतत् कस्य वर्णस्य का शक्तिः इत्यपि ईश्वरेच्छया एव तत्र ईश्वरेच्छा एव तस्य वर्णस्य सा शक्ति। तो वर्णशक्ति पदवी च चित्कला वर्णशक्ति शक्ति पदवी यस्य तादृशी चित्कला भवति एव। तो तत्कथं प्राप्यते? वीरतां गता विविधेन ईरणेन वीरतां गतेभ्यः वीरतां योऽक्षरगणः प्रपद्यते। एभ्यः योऽक्षरगत अक्षरगणः प्रपद्यते तस्य अन्त्यम् ईशसि। त्रिधामकम् अन्त तत्र त्रिधामस्य अन्ते चतुर्थः यद्भवति यद्वा अकार उकार मकार इत्यस्य अन्ते अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषता इत्येव त्रिधामस्य अन्ते या अर्धमात्रा तत्र भवति शब्दार्थयोः यद्वा वर्णानाम् अर्थेभ्यः संधायिनी या ईश्वरेच्छा अर्थात शक्तिः सा तत्र चित्कलात्मिका भगवत्याः स्वरूपं भवति इति अस्मिन् श्लोके प्रतिपादितम्। अस्य विवरणं श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविदायिने चिदानंद घन स्वात्म परमार्थावभाविचार्य प्रणम्यन्ते स्वामिने। आचार्य हनुमंत स्वामी चरण नमो नारायण। नारायण नारायण दिवाकर महाभाग जी स्वामी चरण। श्वः भवतां शिष्याः अत्र आगन्तुं शक्नुवन्ति किम् अष्टम्यां पूजार्थम्? इदानीं परीक्षा चलति। जी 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 तर्हि काक् बाधः नास्ति। श्वतः प्रारभ्यते। अच्छा चलो काक् बाधः नास्ति। अच्छा जी नारायण। प्रणम्यन्ते स्वामी।